सर्वबाधाप्रशमनं त्रैलोक्यस्याखिलेश्वरि। एवमेव त्वया कार्यम् अस्मद्वैरिविनाशनं। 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 सर्वबाधाप्रशमनं त्रैलोक्यसाखिलेश्वरि एवमेव त्वया कार्यम् अस्मद्वैरिविनाशनं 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 सर्वबाधाप्रशमनं त्रैलोक्यसाखिलेश्वरि एवमेव त्वया कार्यम् अस्मद्वैरिविनाशनं। सर्वबाधाप्रशमनं त्रैलोक्यसखिलेश्वरि। एवमेव त्वया कार्यम् अस्मद्वैरिविनाशनं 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 सर्वबाधाप्रशमनं त्रैलोक्यसखिलेश्वरि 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 एवमेव त्वया कार्यम् अस्मद्वैरिविनाशनं। सर्वबाधाप्रशमनं त्रैलोक्यसखिलेश्वरि। एवमेव त्वया कार्यम् अस्मद्वैरिविनाशनं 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 सर्वबाधाप्रशमनं त्रैलोक्यसखिलेश्वरि। एवमेव त्वया कार्यम् अस्मद्वैरिविनाशनं।